अस्य श्री श्रीसुब्रह्मण्यकवचस्तोत्रमहामन्त्रस्य ब्रह्म ऋषिः अनुष्टुप् चन्दः श्रीसुब्रह्मण्यो देवता ॐ नम इति बीजम् भगवत इति शक्तिः सुब्रह्मण्यायेति कीलकम् श्रीसुब्रह्मण्यप्रसादसिद्ध्यद्धे जपे विनियोगः करण्यासः साम् अङ्गुष्ठाभ्याम् नमः सीं तज्जनीभ्याम् नमः सूं मध्यमाभ्याम् नमः सैम् अनामिकाभ्याम् नमः सौङ्कनिष्ठिकाभ्याम् नमः सः करतलकरपृष्ठाभ्याम् नमः अङ्गन्या साम् हृदयाय नमः सीं शिरसे स्वाहा शूं शिखायै वशत् स्तैम् कवचाय हुङ् सौम् नेत्रयाय औषट् सः अस्त्राय पट् भूभुवः दिग्बन्धः सिन्धूरारुण इन्दुकान्तिवदनम् केयूरहारादिभिः दिव्यैराभरणैर्विभूषित तनुम् स्वर्गादिसौख्यप्रदम् अम्भोजाभय शक्ति कुक्कुट धरम् सुब्रह्मण्यम् उपास्महे प्रणमताम्भीति प्रणशोध्यतम् सुब्रह्मण्यो अग्रतः पातु सेनानि पातु प्रस्तुतः गुहो माम् दक्षिणे पातु वक्निजपातु मामतः शिरः महासेन महासेना स्कन्दो रक्षे ललाटकम् नेत्रे मे द्वादशाक्षम् च स्तोत्रे रक्षतु विश्वभृत् मुखम् मे षण्मुखः पातु नाशिकम् शङ्करात्मजा औष्टौ वल्लीपति पातु जिह्वाम् पातु षडक्षकम् देवसेनाधिपतिदन्तम् चुबुकम् बहुडा सुतः कण्ठम् तारकजितु पातु बाहुमान् बाहु हस्तौ शक्तिधरः पातु वक्षपातु पातु शरोदभव हृदयम् वक्निभू पातु कुक्षिं पात्वाम्बिकासुत नाभिं शुभं सुत पातु कटिं पातु हरात्मजा कोष्ठो पातु गजारूढो जह्नु मे जङ्घे विशाको मे पातु पादोमे मे शिखिवाहन सर्वाङ्गाणि भूतेश सप्तदातु पावकी सन्ध्याकाले निशीदिन्याम् दिवप्रातर्जले अग्नेषु दुर्गमे च महारण्ये राजद्वारे महाभये तुमले अरण्यमध्ये च सर्पदुष्टमृगादिषु चोरादिसाध्यसम्भेदे ज्वरादिव्याधिपीडने दुष्टग्रहादिभीतौ च दुर्निमित्ताभिभीषणे अस्त्रशस्त्रनिपाते च पातु मांत्रम् च रन्ध्रकृत् यः सुब्रह्मण्यकवचम् इष्टसिद्धिप्रधः तस्य तापत्रयम् नास्ति सत्यम् सत्यम् वदाम्यहम् धर्मद्धि लभते धर्मम् आत्ताधि च आत्तमाप्नुयात् कामात् लभते कामम् मोक्षादि मोक्षमाप्नुयात् यत्र यत्र जपेत् तत्र तत्र सन्निहितो गुहा पूजाप्रतिष्ठकाले च जपे काले पठेत् सदा सर्वाभीष्टप्रदाम् तस्य महापातकनाशनम् यः पठेत् शृणुयाद्भक्त्या नित्यम् देवस्य सन्निधौ सुब्रह्मण्यप्रसादेन यपमृत्युशोवन्ते യുരാരോഗ്യം ഐശ്വര്യം പുത്രപൗത്രാഭി വർധനം സർവകസ്കന്ദപുരം വൃജേത് ഇതി കൃഷ്ണ സന്ദേശം ശ്രീസുബ്രഹ്മണ്യകൂർണ